ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಗುರುವಾರ. ಸ್ನೇಹಿತರೆ, ಈ ದಿನ ಗುರುವಾರ ಆಗಿರುವಂಥ ಕಾರಣ ವಿಶೇಷವಾಗಿ ಒಂದು ವಿಷ್ಣುವಿನ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ. ಈ ಸ್ತೋತ್ರಕ್ಕೆ ಬಹಳಷ್ಟು ಮಹಿಮೆ ಇದೆ. ಏನು ಅಂತ ಹೇಳಿದ್ರೆ, ಇದು ವಿಷ್ಣುವಿನ ಆಯುಧಾಲಂಕಾರಗಳ ಹೆಸರುಗಳು ಅಂತ ಹೇಳ್ತೀವಿ. ಅಂದರೆ ಆಯುಧದಿಂದ ಅಲಂಕೃತರಾದಂತಹ ವಿಷ್ಣುವಿನ ಹೆಸರುಗಳು ಅಂತ ಹೇಳಿ. ಅಂದರೆ ಲಕ್ಷ್ಮೀಪತಿಯ ಶಂಖ ಪಾಂಚಜನ್ಯ, ಆತನ ಚಕ್ರ ಸುದರ್ಶನ, ಕೌಮೋದಕಿ ಆತನ ಗದೆ, ನಂದಕವೆಂಬುದು ಆತನ ಖಡ್ಗ, ಕೌಸ್ತುಭವೆಂಬುದು ಆತನ ಎದೆಯ ಮಣಿ, ಆತನ ವಕ್ಷಸ್ಥಳದಲ್ಲಿರುವಂತಹ ಮಚ್ಚೆಗೆ ಶ್ರೀವತ್ಸ ಅಂತ ಹೇಳಿ ಹೆಸರನ್ನು ಹೇಳ್ತೀವಿ. ಹಾಗಾಗಿ ನಿತ್ಯವಾಗಿ ವಿಷ್ಣುವಿನ ಈ ಆಯುಧಾಲಂಕಾರಗಳ ಹೆಸರುಗಳನ್ನು ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡೋದ್ರಿಂದ ನಮ್ಮ ಎಷ್ಟೋ ಕರ್ಮಗಳು ದೂರವಾಗತ್ತೆ, ಕಷ್ಟಗಳು ದೂರವಾಗತ್ತೆ ಅನ್ನುವಂಥದ್ದು ಬಹಳ ವಿಶೇಷತೆ ಈ ಸ್ತೋತ್ರಕ್ಕೆ. ಹಾಗಾಗಿ ಈ ದಿನ ಈ ಸ್ತೋತ್ರದ ಒಂದು ಪಾರಾಯಣವನ್ನು ನಾನು ನಿಮಗೆ ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಇದನ್ನು ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಕೊಟ್ಟಿರ್ತೀನಿ, ತಾವು ಕೂಡ ನಿತ್ಯ ಪಾರಾಯಣವನ್ನು ಮಾಡಬಹುದು. ಇವತ್ತು ನಾನು ಇದನ್ನು 108 ಬಾರಿ ನಿಮಗೆ ಪಾರಾಯಣವನ್ನು ಮಾಡಿ ಕೇಳಿಸ್ತಾ ಇದ್ದೀನಿ. ತಾವು ಕೂಡ ಶ್ರದ್ಧೆಯಿಂದ ಈ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡೋದನ್ನು ಮಾಡಿ ಅಥವಾ ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ಮನಸ್ಸಲ್ಲಿ ನಿಮ್ಮ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಕೊಳ್ಳಿ, ವಿಷ್ಣುದೇವರ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡಿಕೊಳ್ಳಿ, ನಮ್ಮ ಕಷ್ಟವನ್ನು ದೂರ ಮಾಡು ಅಂಥೇಳಿ ಅವನಲ್ಲಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡಿ ಈ ಒಂದು ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ನಿಮ್ಮಿಂದ ನಮಗೂ ಕೂಡ ಒಂದು ಸಹಕಾರ ಬೇಕಾಗಿದೆ. ನೀವು ನಮ್ಮ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ಕೊಳ್ಳಿ, ಜೊತೆಗೆ ತಪ್ಪದೆ ಲೈಕ್ ಮಾಡಿ. ನಿಮಗೆ ಲೈಕ್ ಮಾಡೋದ್ರಿಂದ ಯಾವುದೇ ಹಣ ಕಟ್ಟಾಗೋದಿಲ್ಲ, ನನಗೂ ಕೂಡ ಪ್ರೇರಣೆ ಆಗುತ್ತೆ ಅಂತ ಹೇಳಿ ಬನ್ನಿ ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ ನಂದಕಃ ಕೌಸ್ತುಭೋ ಮಣಿಃ ಚಾಪಃ ಶಾಂಘಂ ಮುರಾರೇಸ್ತು ಶ್ರೀವತ್ಸೋ ಲಾಂಛನಂ ಸ್ಮೃತಂ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ ನಂದಕಃ ಕೌಸ್ತುಭೋ ಮಣಿಃ ಚಾಪಃ ಶಾಂಘಂ ಮುರಾರೇಸ್ತು ಶ್ರೀವತ್ಸೋ ಲಾಂಛನಂ ಸ್ಮೃತಂ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ ನಂದಕಃ ಕೌಸ್ತುಭೋ ಮಣಿಃ ಚಾಪಃ ಶಾಂಘಂ ಮುರಾರೇಸ್ತು ಶ್ರೀವತ್ಸೋ ಲಾಂಛನಂ ಸ್ಮೃತಂ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ ನಂದಕಃ ಕೌಸ್ತುಭೋ ಮಣಿಃ ಚಾಪಃ ಶಾಂಘಂ ಮುರಾರೇಸ್ತು ಶ್ರೀವತ್ಸೋ ಲಾಂಛನಂ ಸ್ಮೃತಂ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ ನಂದಕಃ ಕೌಸ್ತುಭೋ ಮಣಿಃ ಚಾಪಃ ಶಾಂಘಂ ಮುರಾರೇಸ್ತು ಶ್ರೀವತ್ಸೋ ಲಾಂಛನಂ ಸ್ಮೃತಂ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ ನಂದಕಃ ಕೌಸ್ತುಭೋ ಮಣಿಃ ಚಾಪಃ ಶಾಂಘಂ ಮುರಾರೇಸ್ತು ಶ್ರೀವತ್ಸೋ ಲಾಂಛನಂ ಸ್ಮೃತಂ. ಶಂಕೋ ಲಕ್ಷ್ಮೀಪತೇಃ ಪಾಂಚಜನ್ಯಶ್ಚಕ್ರಂ ಸುದರ್ಶನಂ ಕೌಮೋದಕೀ ಗದಾ ಖಡ್ಗೋ नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु। श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु। श्रीवत्सो लाञ्छनं स्मृतम्। शङ्को लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गदा खड्गो नन्दकः कौस्तुभो मणिः चापः शाङ्घं मुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम्।